विश्वं दर्पणदृश्यमाननगरे तुल्यनिजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथ निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवेद्वयं तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलन वैचित्र्यचित्रीकृतं मायावेव विजृम्भयत्यपि महायोगी वयः स्वेच्छया। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदा हृदयरे विद्या स्वरूपात्मकं भास्ये स्वप्नभसा यथा किलं जगद्भासति भासे स्वतः तं भास्येऽपि न भाति भासकमिले यस्य स्वयं भासते। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। नानाचित्रघटोदरसित महादीपप्रभाभास्वरं ज्ञानं यस्सु तथा समस्त जगद्भासयति भासते स्फुटं भूमिवाणी पर्वता तं खं भाति यत्साक्षिकम्। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। देहं प्राणमपि इन्द्रियाण्यपि च चित्तं न च नाहं न च द्रव्यां तद्विलक्षणं ब्रह्मदलादेव ये हल्कजं मतः इति व्याघ्रपतङ्गमत्स्य पुरुषाद्याश्चानुभवव्याघाता। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात्